ओम हन हनुमते नमः। श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः समार रघुनंदनम हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रः सहायो मां किं करिष्यति युयं मम। ओम हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालांगुल निक्षेपैर निहताखिल राक्षसा श्रीराम हृदयानंद विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणांचलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लंकेशरो वीरो निशंकः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लंकां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम्। इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम्। ग्रह भूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिग्रं नरो मुच्येत संकटात्। इत्ततः स तुलसीदासः समार रघुनंदनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रः सहायो मां किं करिष्यति युयं मम। ओम हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालांगुल निक्षेपैर निहताखिल राक्षसा श्रीराम हृदयानंद विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणांचलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लंकेशरो वीरो निशंकः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लंकां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम्। इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम्। ग्रह भूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिग्रं नरो मुच्येत संकटात्। इत्ततः स तुलसीदासः समार रघुनंदनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रः सहायो मां किं करिष्यति युयं मम। ओम हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालांगुल निक्षेपैर निहताखिल राक्षसा श्रीराम हृदयानंद विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणांचलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लंकेशरो वीरो निशंकः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लंकां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम्। इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम्। ग्रह भूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिग्रं नरो मुच्येत संकटात्। इत्ततः स तुलसीदासः समार रघुनंदनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रः सहायो मां किं करिष्यति युयं मम। ओम हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालांगुल निक्षेपैर
निहताखिलराक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत सङ्कटात् इत्ततः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मणसयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिलराक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत सङ्कटात् इत्ततः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मणसयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिलराक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत सङ्कटात् इत्ततः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मणसयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिलराक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु
रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत संकटात् इत्यतः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिल राक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत संकटात् इत्यतः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिल राक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत संकटात् इत्यतः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण सयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिल राक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाज्य ताशक्ति प्रकटीकुरु येन लङ्केशरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं त्वं रक्ष माम् इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छितः फलम् ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत संकटात् इत्यतः स तुलसीदासः समार रघुनन्दनं हनुमन्तं तत्पुरस्तात्
तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्रस्सहायो मां किं करिष्यति युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहताखिलराक्षसा श्रीराम हृदयानन्द विपत्तो शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाञ्चलं युतं यया जीवतवानाद्य ताशक्ति प्रकटीकुरु। येन लङ्केश्वरो वीरो निशङ्कः विजस्तव्या दुर्निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्यं त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रेतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं त्वं रक्ष माम्। इत्यष्टकं हनुमत्यः पठेत् सर्दयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितः फलम्। ग्रहभूतादिते घोरे रणे राजभयेऽथवा त्रिवारं पठेनाच्छिघ्रं नरो मुच्येत सङ्कटात्। इतेसरे गोस्वामी तुलसीदास विरचितं हनुमानाष्टकं सम्पूर्णम्।